धर्मेण किं भवति धर्मेणापि स्वर्गस्य प्राप्तिः भवति अस्माकं परंपरायां स्वर्ग स्वर्गः अस्माकं प्रयोजनं नास्ति अस्माकं प्रयोजनम् अस्ति मोक्षः तर्हि धर्मेण स्वर्गः लभ्यते क्षीणे पुण्ये मर्त्यलोकं मिशन्ति पुनः अस्मिन् लोके पुनरागमन् आगन्तव्यम् इति जन्ममृत्युव्यवस्था समाप्ता न भवति तर्हि अतः मोक्षावस्थायां समग्रस्य धर्मस्य समग्रस्य अधर्मस्य च नाशः अपेक्षितः ज्ञान अतएव तत्र गीतायां भगवता उक्तमस्ति ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुतिर्जन सर्वकर्माणि नाम शुभकर्माणि अशुभकर्माणि च इति ज्ञातव्यमस्ति तत्र अस्माभिः अपवर्गविषये चर्चा ह्यस्तनदिवसे कृता अपवर्गशब्दस्य बहुविधं व्याख्यानं सम्भवति एकं व्याख्यानं मया अत्र अपवर्ग अपवर्ग इति रीत्या अस्माभिः चर्चितम् अत्र तस्य बहु आवश्यकता नास्ति भवती ज्ञातमेव भवेत् इदानीम् अहम् अग्रे गच्छामि न्यायदर्शन चर्चावसरे वैशेषिकदर्शनस्यापि चर्चा अवश्यं करणीया अतः किञ्चित् तत्र अहं स्पर्शमात्रं करोमि बहु अधिकं व्याख्यानं न करोमि वैशेषिकदर्शनम् एव काणादर्शनं पुनश्च औलुक्यदर्शनम् इत्यपि तत्र एतस्यैव दर्शनस्य नामान्तराणि वैशेषिकदर्शनम् इति नाम कथम् इति जिज्ञासायाम् अत्र मतान्तराणि अत्रापि सन्ति एकम् एव मतं प्रसिद्धम् अहं तद् अत्र वदामि वैशेषिकदर्शने एकः विशेषनामकः विशिष्टः पदार्थः स्वीकृतः वर्तते तस्य पदार्थस्य परिचयः कः इति अग्रे वयं वदिष्यामः तर्हि वैशेषिक विशेषनामकस्य विशेषपदार्थस्य विशिष्टपदार्थस्य विवेचनेन इदं दर्शनं वैशेषिकदर्शनम् इति ख्यातम् महर्षिकणादेन इदं दर्शनं प्रोक्तम् अतः काणाददर्शनम् इति ख्यातम् कणादमहर्षे एव अपरं नाम औलुक्यम् उलूकः इति कश्चन महर्षिः आसीत् तस्य वंशे अस्य महर्षेः जन्म जातम् इति औलुक्यं तस्य महर्षेः नाम तस्मात् कारणात् अस्तस्य तत्प्रतिपादितस्य दर्शनस्य औलुक्यदर्शनम् इति नाम जातम् इति नामविषये चर्चा महर्षिकणादेन वैशेषिकसूत्रं विरचितम् यथा सर्वेषां वयं जानीमः एव तत्तत् शास्त्रप्रदर्शक प्रवर्तकाः ये आचार्यः तैः आचार्यैः सूत्राणि निर्मितानि तथैव महर्षिकणादेन वैशेषिकसूत्रं तदेव वैशेषिकदर्शनम् इति वयं वदामः तस्मिन् सूत्रोपरि बहुविधानि व्याख्यानानि जातानि तत्र उच्यते रावणेनापि तत्र भाष्यं कृतं वर्तते रावणभाष्यम् इति श्रूयते परन्तु तत् सः ग्रन्थः उपलब्धः नास्ति इदानीं यः ग्रन्थः उपलब्धः प्रसिद्धः तत्र वैशेषिकभाष्यं प्रशस्तपादाचार्येण विरचितम् अस्ति पुनश्च कालान्तरे शङ्करमिश्रेण साक्षात् सूत्रोपरि उपस्कारनामिका टीका अपि विरचिता वर्तते भाष्यपरम्परायाम् अनेकैः आचार्यैः व्याख्यानानि विहितानि तत्र अत्र कानिचन प्रसिद्धानि व्याख्यानानि व्योमशिवाचार्यस्य व्योमवती टीका प्रशस्तपादभाष्योपरि उदयनाचार्यस्य किरणावली टीका गिरिधराचार्यस्य न्यायकन्दली टीका शङ्करमिश्रस्य कणादरहस्यम् इति एतानि प्रसिद्धानि व्याख्यानानि महर्षिगौतमः किञ्चित् महर्षिकणादः सूत्रस्य आरम्भे इदं द्वितीयं सूत्रं यतो विदयनिःश्रेयसः सिद्धिः स धर्मः इति धर्मस्य परिभाषां वदति प्रायः सर्वैः भवद्भिः श्रुतमेव भवेत् धर्मस्य का परिभाषा इति विचारावसरे प्रायः विद्वांसः एतस्य शुद्ध सूत्रस्य उद्धरणं कुर्वन्ति यतो विदयनिःश्रेयसः सिद्धिः स धर्मः यस्मात् अभ्युदयस्य अभ्युदयः शब्देन ऐहिकी उन्नति अस्मिन् लोके या श्रीवृद्धिः सम्पत्ति अस्म इत्यादिकम् ऐहिकी या उन्नति सा उन्नति अभ्युदयपदेन ज्ञायते पुनश्च निःश्रेयसं नाम अपवर्गः पारलौकिकी उन्नति अपवर्गः मोक्षः येन इहलोके परलोके च निःश्रेयसस्य अभ्युदयस्य च प्राप्तिर्भवति स एव धर्मः इति धर्मस्य परिभाषा महर्षिकणादेन प्रतिपादिता वर्तते धर्मस्य प्रतिपादनानन्तरं महर्षिकणादः पदार्थानां परिचयं वदति तर्हि वैशेषिकदर्शने यदि वयं सूत्रं पश्यामः साक्षात्
अत्र सूत्रे केवलं षट् पदार्थाः प्रतिपादिताः सन्ति द्रव्यगुणकर्मसामान्यविशेषसमवायाः किन्तु कालान्तरे अन्यैः आचार्यैः विवेचितम् अत्र अभावस्यापि गणना करणीया वर्तते पुनश्च यद्यपि सूत्रकारेण साक्षात् विभाजकसूत्रे अभावस्य उल्लेख यद्यपि न कृतः तथापि पश्चात् अन्यानि तथा सूत्राणि लिखितानि सन्ति येषु सूत्रेषु तेषां सूत्राणां व्याख्यानम् अभावपदार्थस्य स्वीकृतिं विना न सम्भवति इति रीत्या सूत्रकारस्यापि अभिमतिः अत्र आसीत् इति व्याख्यानं कुर्वन्ति अतः प्रायः इयं परम्परा दृढा जाता वैशेषिकदर्शने सप्तपदार्थाः सन्ति इति द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः एते सप्तपदार्थाः वैशेषिकदर्शनोक्ताः सन्ति न्यायदर्शने अस्माभिः यद् ज्ञातं प्रमाणप्रमेय इत्यादि षोडशपदार्थाः तत्र प्रतिपादिताः सन्ति इदानीम् अहं तृतीया या परम्परा अस्ति न्यायवैशेषिकदर्शनस्य परम्परा न्यायवैशेषिकदर्शनम् अस्माभिः ज्ञातम् एका या धारा अस्ति सा न्यायस्य परम्पराधारा अपरा अस्ति वैशेषिकपरम्पराधारा यद्यपि पूर्वं पृथक् रूपेण न्यायस्य धारा दृश्यते वैशेषिकस्यापि परम्परा दृश्यते किन्तु कालान्तरे सा धारा वाराद्वयं मिलति तदनन्तरं सा परम्परा न्यायवैशेषिकपरम्परा इति वयं वक्तुं शक्नुमः यथा अस्माभिः ज्ञातम् उदयनाचार्यस्य वयं यदि नाम स्वीकर्तुं शक्नुमः अत्र यद्यपि इदमेव अयमेव आचार्यः मुख्यः इति वक्तुं न शक्यते कुतः आरब्धम् इति इयं परम्परा इति तत्र निश्चितं नास्ति इदम् इत्थं कृतया वक्तुं न शक्यते परन्तु प्रमुख आचार्याणां मया यदा नाम पश्यामः तदा उदयनाचार्येण न्यायसूत्रेषु अपि न्यायपरम्परायामपि ग्रन्थाः लिखिताः वैशेषिकपरम्परायामपि ग्रन्थानां रचना कृता यथा वैशेषिकभाष्ये किरणावलीटीका विरचिता तर्हि न्यायपरिशुद्धि उदयनाचार्येण विरचिता न्यायवैशेषिकयो यद्यपि वयं पश्यामः न्यायसूत्रे एव न क्षम्यतां सूत्रे न न्यायभाष्ये एव भाष्यकारेण षोडशपदार्थानां प्रतिपादनक्रमे सन्ति च अन्येपि पदार्थाः इति रीत्या द्रव्यगुणकर्मसामान्यविशेषः इति रीत्या वैशेषिकपदार्थानां तत्र सूचना कृता वर्तते एतेन अस्माभिः ह्यस्तनदिवसे विचर्चितं न्यायवैशेषिकपरम्परा न्यायदर्शनं वैशेषिकदर्शनम् एतयोः समानतन्त्रत्वम् अस्ति नाम क्वचिदेव भेदः मतभेदः बहुषु विषयेषु मतभेदः नास्ति अत एव दर्शनानां यदा परिगणना विधीयते अस्माभिः ह्यः दृष्टं न्यायवैशेषिकम् एकं दर्शनं साङ्ख्ययोगः इति एकं दर्शनं मीमांसा इति एकं दर्शनं तथा रीत्या अपि वयं विभागं कुर्मः अतः न्यायवैशेषिकम् इति एकं दर्शनम् इति रीत्या वयं यदा पश्यामः सा धारा अपि प्रायः उदयनाचार्यप्रभृतिकालतः द्रष्टुं शक्नुमः तर्हि न्यायवैशेषिकपरम्परायां किं भवति न्यायस्यापि पदार्थाः स्वीक्रियन्ते वैशेषिकस्यापि पदार्थाः स्वीक्रियन्ते तत्र न्यायदर्शने प्रतिपादितानां षोडशपदार्थानां वैशेषिकदर्शने प्रतिपादितेषु सप्तपदार्थेषु अन्तर्भावः क्रियते कथम् अन्तर्भावः इति इदानीम् अहं तत्र न गच्छामि यदि भवतां जिज्ञासा अस्ति चेत् तत्र न्यायसिद्धान्तमुक्तावल्याः दिनकरी या टीका वर्तते तत्र दिनकरी व्याख्याने प्रतिपदार्थं कुत्र कस्य कथम् अन्तर्भावः इति सम्यक् प्रतिपादितं वर्तते तत्र भवन्तः द्रष्टुं शक्नुवन्ति तथा च इदानीम् एतावदेव ज्ञातव्यं षोडशपदार्थानां सप्तपदार्थेषु अन्तर्भावः सम्भवति तत्र विरोधः नास्ति अतः न्यायवैशेषिकपरम्परायां सप्तपदार्थाः प्रतिपाद्यन्ते वैशेषिकपदार्थाः स्वीकृताः किन्तु यदा प्रमाणस्य व्याख्यानं वयं कुर्मः यतोहि अस्माभिः ज्ञातमेव न्यायदर्शनं नाम प्रमाणशास्त्रं महर्षि गौतम षोडशपदार्थेषु अपि प्रथमः पदार्थः प्रमाणं प्रमाणप्रमेयसंशय इति आरम्भः प्रमाणम् इति प्रथमः पदार्थः तर्हि प्रमाणस्य प्राधान्यं न्यायशास्त्रे वर्तते किञ्च न्यायशास्त्रे चत्वारि प्रमाणानि स्वीकृतानि सन्ति वैशेषिकदर्शने च प्रमाणद्वयं स्वीकृतं वर्तते प्रत्यक्षम् अनुमानं च इति प्रमाणद्वयं वैशेषिकदर्शने स्वीकृतं वर्तते न्यायदर्शने च चत्वारि प्रमाणानि प्रत्यक्षम् अनुमानम् उपमानं शब्दः
यदा वयं न्यायवाचकदर्शनं पठामः वयं चत्वारि प्रमाणानि पठामः अतः शब्दपदार्थः वैशेषिकमताभिमतशब्दपदार्थाः स्वीकृताः सन्ति न्यायाभिमत चत्वारि प्रमाणानि स्वीकृताः सन्ति एवं रीत्या यत्र विरोधः नास्ति तेषां पदार्थानां सङ्ग्रहं कृत्वा वयं न्यायवैशेषिकदर्शनं पठामः न्यायशाविपदार्थानां परिचयः तेन तत्र ज्ञायते भवति वैशेषिकपदार्थानामपि परिचयः तत्र भवति इयं परम्परा न्यायवैशेषिकपरम्परा मध्ये आरब्धा तदनन्तरं प्रायः द्वादशशताब्द्याः अन्ते गङ्गेशोपाध्यायेन एकः ग्रन्थः लिखितः तत्त्वचिन्तामणिः इतः आरभ्य एका नवीना परम्परा आरब्धा सा एव परम्परा नव्यन्यायपरम्परा नवीनन्यायपरम्परा इतः पूर्वं या न्यायपरम्परा या सा यः इतः पूर्वं यः न्यायः वर्तते सः प्राचीनन्यायः इति उच्यते गङ्गेशोपाध्यायानन्तरं न्यायस्य या परम्परा अस्ति सा परम्परा नवीनन्यायपरम्परा नव्यन्यायः तर्हि नव्यन्याये अपि न्याय सप्तपदार्थानां विवेचनं वयं कुर्मः वैशेषिकपदार्थानां किञ्च चत्वारि प्रमाणानि यानि सन्ति तेषां प्रमाणानां विवेचनं कुर्मः भवद्भिः ज्ञातं भवेत् यथा कोऽपि बालकः न्यायशास्त्रं पठति चेत् भवान् पृच्छतु भवान् न्यायशास्त्रं पठति तस्य आरम्भिकः ग्रन्थः कः तर्हि तर्कसङ्ग्रहं पठति तर्हि तर्कसङ्ग्रहं पठति वदति अहं न्यायशास्त्रं पठामि परन्तु तत्र सप्तपदार्थाः प्रतिपादिताः सन्ति द्रव्यगुणकर्म सामान्य विशेषसमवायाभावः सप्तपदार्थः इति ग्रन्थस्य आरम्भः भवति तर्हि वैशेषिकदर्शनम् इति न वदति न्यायदर्शनम् इति वदति तर्हि नाम तु न्याय इति जातं नव्यन्याय इति जातं किन्तु अस्मिन् काले इदानीं वयं यदि कश्चन वदति अहं न्यायशास्त्रं पठति तन्नाम सः न्यायवैशेषिकशास्त्रं पठति शुद्धस्य न्यायस्य तथा परम्परा प्रसिद्धा नास्ति यद्यपि एम् ए इत्यादिषु प्रायः जनाः तर्कभाषां पठन्ति तर्कभाषाग्रन्थः तत्र षोडशपदार्थानां तत्र प्रतिपादनं वर्तते यद्यपि किन्तु मध्ये सप्तपदार्थानामपि तत्र अन्तर्भावः कृतः एव वर्तते अत एव सोऽपि ग्रन्थः शुद्धरूपेण वैशेषिकग्रन्थः इति न सोऽपि न्यायवैशेषिकग्रन्थः इत्येव मन्तव्यम् अस्तु गङ्गेशोपाध्यायमहोदयेन तत्त्वचिन्तामणिग्रन्थः विरचितः तत्र प्रमाणाधारीकृत्य इतः पूर्वं प्राचीनन्याय किम् आसीत् प्रमेयानां प्राधान्यं प्रमेयः नाम प्रमेयशब्दस्य अग्रे वयं चर्चां करिष्यामः सामान्यतः प्रमेयः नाम पदार्थः आत्मा स्वर्गः अपवर्गः इत्यादि विषयाः तेषां विषयाणां मुख्यरूपेण चिन्तनं भवति स्म प्रमेयप्रधानं नवीनन्यायः तु प्रमाणप्रधानः अत्र प्रमाणस्य प्राधान्येन विवेचनं भवति यतोहि तत्त्वचिन्तामणिकारः वदति मानाधीनामेयसिद्धिः मानं नाम प्रमाणं प्रमाणाधीना प्रमेयसिद्धिः प्रमाणं विना प्रमेयस्य सिद्धिः न सम्भवति इति रीत्या प्रमाणस्य विवेचनं व्याख्यानम् आवश्यकं वर्तते इति प्रमाणे तैः अधिकः श्रमः विहितः तत्रापि वयम् अस्माभिः ह्यः अपि चिन्तितम् अनुमानप्रमाणस्य यद् द्वितीयं प्रमाणं वर्तते तस्य आधिक्येन चर्चा कृता वर्तते अतः अत्र नवीनन्याये प्रमाणस्य आधिक्येन विवेचनम् अस्ति एकः मुख्यः भेदः अपरं तु अत्र नवीनन्याये पारिभाषिकशब्दानाम् आधिक्येन प्रयोगः अस्ति यदि वयं तत्र वयं चर्चां करिष्यामः अवसरे लब्धे सति अवच्छेदकता अवच्छिन्नता प्रकारता विशेष्यता निरूप्यता निरूपकता इत्यादि शब्दानाम् आधिक्येन प्रयोगः अस्ति नवीनन्याये प्राचीनन्याये एतेषां शब्दानां प्रयोगस्तु आसीत् किन्तु मुख्यतया नासीत् बहुलतया नासीत् क्वचित् क्वचिदेव एतेषां शब्दानां प्रयोगः आसीत् किन्तु नव्यन्यायपरम्परायां तु एतेषां पारिभाषिकशब्दानां परिचयं विना प्रवेशः एव न दुष्करः भवति अतः किञ्चित् काठिन्यमपि अत्र भवति नवीनन्याये प्रवेशे काठिन्यं नव्यन्यायस्य अत एव जनाः वदन्ति इदं शास्त्रं व्याघ्रमुखं वर्तते दर्शने भीतिः दर्शनादेव यथा एकं शब्दम् अहम् अत्र वदामि घटवद्भूतलम् इति शब्दस्य प्रयोगः घटवद्भूतलम् इति कश्चन वदति चेत् सामान्यतः सर्वैः अर्थः अवगम्यते किन्तु नैयायिकं कश्चन यदि पृच्छति भवान् वदतु न्यायदृष्ट्या
अस्य प्रयोगः कथं वाक्यस्य प्रयोगः कथं करणीय तदा नैयायिकः वदिष्यति संयोग संबंध अवच्छिन्न घटत्वा अवच्छिन्न घटनिष्ठ आधेयता निर्मित भूतलत्वा अवच्छिन्न भूतलनिष्ठ अधिकरणता अवधूतलम् एवं यह शब्द प्रयोग घटवद भूतलम इति लघु शब्देन यह अर्थ आगतः तस्मात् अतिरिक्तः तथा तत्र कश्चन विशिष्ट अर्थ नास्ति तथापि तस्य किमपि विशिष्टं प्रयोजनं वस्तुतः अस्ति येन संदेह यदा वयं लक्षणं रचयामः तदा तत्र संदेहस्य अव्याप्ति अतिव्याप्त्यादि दोषाणां संभावना भवति तेषां दोषाणां परिहाराय एवं विधः परिष्कारः आवश्यकः किन्तु प्रथमतः कश्चन शृणोति चेत् यः संस्कृतं जानाति भाषां जानाति काव्यादिकं जानाति चेदपि अस्य वाक्यस्य वाक्यार्थबोधं कर्तुं सः नैव शक्नोति यावत् तत्र प्रविष्टानां प्रकारता अवच्छेद्यता अवच्छिन्नता इत्यादि शब्दानां कथं प्रयोगः भवति इति न जानाति अतः किन्तु एतस्य ज्ञानानन्तरम् अत्यन्तम् अपि दीर्घं वाक्यं भवेत् तस्य वाक्यस्य बोधः केनापि कर्तुं शक्यते अतः प्राथमिकरूपेण किञ्चित् काठिन्यम् अत्र प्रतिभाति किन्तु तत्र प्रवेशानन्तरं तु अत्यन्तं सुकरम् अस्ति किमपि काठिन्यं नास्ति एव अतः तत्र शीघ्रं पलायनं न करणीयं कदाचित् आरम्भे नागतम् ओहो कठिनम् अस्ति इति कृत्वा पलायनं मास्तु किञ्चित् धैर्यम् अस्तु यदा बोधः भविष्यति तत्र रीतिः ज्ञायते तदनन्तरम् अत्यन्तं सुकरम् इदं शास्त्रं वर्तते तर्हि नब्बे न्यायस्यापि मया सामान्यरूपेण तत्र एकस्यैव अत्र नाम मया गृहीतं गङ्गेश उपाध्यायः तदनन्तरं दीर्घा परम्परा वर्तते तत्र रघुनाथशिरोमणिमहोदयः जगदीश तर्कालङ्कारः इत्यादि अस्ति अहम् इदानीं तत्र परम्परायाम् अधिकं न गच्छामि अत्र एकम् एतत् अहं स्किप् करोमि सप्तपदार्थाः इदानीम् अस्माकं विषयप्रवेशः भवति न्यायशास्त्रे प्रवेशः यतोहि इदानीम् उक्तं यद्यपि एते वैशेषिकपदार्थाः किन्तु न्यायशास्त्रं पठामि इत्यस्य नाम न्यायवैशेषिकशास्त्रं पठामि अतः सप्तपदार्थाः एव अस्माकं मुख्यरूपेण प्रतिपाद्यन्ते तर्हि एतेषु एते सप्तपदार्थाः जगति एपि पदार्थाः सन्ति तेषां सर्वेषां विभागः अन्तर्भावः एतेषु सप्तसु भवति यत्किमपि वस्तु दृश्यते तद्वस्तु द्रव्यं वा गुणः वा कर्म वा सामान्यं वा विशेषो वा समवायो वा अभावो वा तदतिरिक्तं किमपि नास्ति अतः सप्तानां पदार्थानां यदि वयं ज्ञानं कुर्मः तर्हि सर्वेषां पदार्थानां ज्ञानं जातम् इदानीम् एकः अत्र प्रश्नः भवितुं शक्नोति जनाः पृच्छन्ति किमर्थं सर्वेषां पदार्थानां ज्ञानं यतोहि प्रारम्भे भवता उक्तं तत्त्वज्ञानात् निःश्रेयसाधिगमः निःश्रेयसस्य मोक्षस्य अधिगमः भवतु इति रीत्या शास्त्रं पठ्यते तर्हि किमर्थं द्रव्यगुणानां ज्ञानस्य तत्र अपेक्षा किमर्थम् अस्ति तर्हि तत्र इदं ज्ञातव्यं वस्तुप्रतिपादनस्य रीतिद्वयं परम्पराद्वयं मार्गद्वयम् अस्ति पद्धतिद्वयं कदाचित् गौः परिचयः देयश्चेत् अयं गौ अङ्गुलिनिर्देशपूर्वकम् इदम् इत्थम् इति रीत्या प्रतिपाद्यते कदाचित् तथा केचन पदार्थाः भवन्ति तेषाम् इदम् इत्थम् इति रीत्या प्रतिपादनं कर्तुं नैव शक्यते तदर्थं नेति नेति इति या परम्परा वेदे अस्माभिः श्रूयते नेति नेति इति रीत्या भगवती श्रुति वेदः परमात्मनः विवेचन निरूपणं करोति इति तत्र रामायणे एकः तत्र प्रसङ्गः आगच्छति तथा यदा वनगमनक्रमे तत्र वनस्त्रियः मातरं सीतां पृष्टवत्यः अनयोः रामलक्ष्मणयोः मध्ये भवतः भर्ता कः पति इति सीतां प्रति तर्हि सीता किं कृतवती अङ्गुलिनिर्देशेन लक्ष्मणं प्रति दर्शयित्वा अयं मम देवरः इति तर्हि अयं मम देवरः इति कथनेन तैः तत् ताभिः वनस्त्रीभिः ज्ञातं कः राम इति तर्हि साक्षात् अङ्गुलिनिर्देशं विनापि इदमित्थम् इति निर्देशं विनापि तत्त्वसाक्षात्कारः वस्तु जिज्ञासायाः निवृत्तिः सम्भवति यतोहि तत्र जनाः वदन्ति भगवती श्रुति सीता तु मायारूपा अथवा वेदरूपा श्रुतिरूपा वर्तते श्रुति परमात्मानं साक्षात् इदमित्थं कृत्वा नैव निर्दिशति अतः लक्ष्मणमुखेन नेति नेति इति रीत्या प्रतिपादयति तथैव
आत्मनः ज्ञानं यदा करणीयं तत्वज्ञानं करणीयं नाम आत्मज्ञानं करणीयं चेत् इद अयम् आत्मा इति एका रीतिः वर्तते परन्तु सामान्यतः सर्वेषां तथा बोधः नैव भवति अतः यदा अन्येषां पदार्थ सर्वेषां पदार्थानां यदा ज्ञानं भवति तदा इदं न इदं न इदं न घटः न आत्मा पटः न आत्मा गुणः न आत्मा कर्म न आत्मा सामान्यं न आत्मा इत्यादिरीत्या नेतिनेतिमाध्यमेन व्यावृत्तिरूपेण व्यावृत्तिद्वारा आत्मनः वास्तविकं स्वरूपं वयं ज्ञातुं शक्नुमः इति रीत्या लौकिकपदार्थानामपि ज्ञानम् अपेक्षितम् इति दृष्ट्या यद्यपि तत्त्वज्ञानं यद्यपि शास्त्रस्य प्रयोजनं तथापि पदार्थानां प्रतिपादनं कृतम् इति तथा समाधानं वयं वक्तुं शक्नुमः अपरं च यतो हि न केवलं निःश्रेयसम् अस्माकम् उद्देश्यम् अभ्युदयः अपि अस्माकम् उद्देश्यं वर्तते तर्हि अभ्युदयार्थम् ऐहिकलोके ये पदार्थाः सन्ति तेषां पदार्थानां ज्ञानम् अत्यन्तम् आवश्यकं वर्तते अतः पदार्थानां निरूपणं वीतम् इत्यपि वयं समाधानं दातुं शक्नुमः इदानीं द्रव्यस्य चर्चां वयं कुर्मः प्रथमः पदार्थः वर्तते अस्माकं द्रव्यं द्रव्यपरिचयः तत्र न्यायशास्त्रे नवद्रव्याणि सन्ति पृथिवी जलं तेजः वायुः आकाशः आकाशं कालः दिक् आत्मा एतानि नवद्रव्याणि सन्ति तर्हि प्रत्येकस्य वयं परिचयं कुर्मः अस्तु प्रथमं अत्र चत्वारः पदार्थाः पृथिवी जलं तेजः वायुः एतेषां चतुर्णां पदार्थानां विवेचनं प्रथमम् आदौ कुर्मः तर्हि तत्र किमस्ति प्रथममस्ति एतेषां वयं द्वैविध्यं विभागं कुर्मः द्विविधा विभागं कुर्मः नित्यम् अनित्यं पृथिवी जलं तेजः वायुः एतेषां चतुर्णां वेदद्वयं नित्यम् अनित्यं नाम नित्या पृथिवी नित्यं जलं नित्यं तेजः नित्यो वायुः अनित्या पृथिवी अनित्यं जलं अनित्यं तेजः अनित्यो वायुः इति पृथिवी द्विविधा नित्या अनित्या च जलं द्विविधं नित्यम् अनित्यं च नित्यं किम् इति उक्ते परमाणुरूपं नित्यम् अनित्यं किम् इत्युक्ते कार्यरूपम् इदानीम् अत्र जिज्ञासा भवति परमाणुरूपं किं कार्यरूपं किम् इति तर्हि तदर्थं मम पार्श्वे एकं वीडियो अस्ति लघु तदहम् इदानीं दर्शयितुम् इच्छामि अस्तु अत्र सृष्टिप्रक्रिया इति वीडियो अस्ति अत्र मया लघु लघु यद् बिन्दवः सन्ति ते बिन्दवः तत्र परमाणुरूपेण चित्रिताः सन्ति इदानीं किमस्ति यदा प्रलयकालः प्रलयकाले ये नित्याः पदार्थाः भवन्ति ते तु स्थास्यन्ति परन्तु ये अनित्याः पदार्थाः तेषां सर्वेषां सर्वथा विनाशः भवति एवं तत्र वैशिष्टिकभाष्ये एवं व्याख्यानं कृतं वर्तते तदनन्तरं सृष्टेः आरम्भे यदा ईश्वरस्य इच्छा भवति शुश्रूषा भवति स्रष्टुम् इच्छा भवति एकोऽहं भविष्यामि इत्यादि उपनिषत्सु वाक्यम् आगच्छति परन्तु अत्र किं सङ्गतं भवति न वा इति अन्या कथा परन्तु सृष्टि कथं भवति इत्युक्तौ तत्र परमाणवः सन्ति वायुमण्डले परमाणवः स्थिताः सन्ति तेषु परमाणुषु ईश्वर इच्छावशात् क्रिया जायते क्रिया परमाणुषु क्रिया जायते तर्हि द्वयोः परमाणोः संयोगः भवति द्वाभ्यां परमाणुभ्याम् एकं नवीनं द्रव्यम् उत्पद्यते एकं नवीनं द्रव्यम् उत्पद्यते तस्य नवीनस्य द्रव्यस्य नाम दणुकम् एवं परमं प्रथमं भगवत् इच्छा तदनन्तरं परमाणु कर्म क्रिया तदनन्तरं परमाणुद्वयसंयोगः तेन दणुकोत्पत्ति एवं रीत्या दणुकस्य बहूनां दणुकानाम् उत्पत्तिर्जायते सृष्टे आरम्भे इदानीम् अस्माभिः यत् ज्ञातव्यमस्ति दणुकं कथम् उत्पद्यते इत्युक्तौ द्वाभ्यां परमाणुभ्याम् एकं दणुकम् उत्पद्यते इदं मनसि चिन्तनीयं त्रिभिः परमाणुभिः दणुकम् उत्पद्यते इति नास्ति केवलं द्वाभ्यां परमाणुभ्याम् एकं दणुकम् उत्पद्यते एवम् इतः परम् इदानीं पश्यतु इदानीं यत् अत्र दणुकत्रयमस्ति दणुकत्रयं
कृपया त्रिषु देणुकेषु त्रिषु देणु अच्छा मध्ये शब्दः मास्तु केचन वदन्ति इति मन्ये विश्वनाथ महोदय आम स्वकीय वीडियो ध्वनि म्यूट क्रियताम् आम तत् तत् वीडियो म्यूट कृतमेव वर्तते आम् एवम् इदानीं श्रूयते मम शब्दः सम्यक् बहु सम्यक् अस्तु तर्हि इदानीम् अत्र धेणुकत्रयं वर्तते तथैव यथा द्वाभ्यां परमाणुभ्यां धेणुकम् उत्पद्यते उत्पन्नं तथैव त्रिभिर्धेणुकं त्रिभिर्धेणुकै एकं नवीनं द्रव्यम् उत्पद्यते तस्य नवीनस्य द्रव्यस्य नाम भवति त्रेणुकम् एकं नवीनं द्रव्यं त्रेणुकम् अस्य त्रेणुकम् इति एकं नाम त्रश्रेणुः इति अपरं नाम त्रुटिः इति अपरं नाम त्रुटिः इति नाम तथा प्रसिद्धं नास्ति त्रेणुकम् अथवा त्रश्रेणुः इति नाम प्रसिद्धं वर्तते एवं रीत्या बहूनां त्रेणुकानाम् उत्पत्तिर्जायते इदानीं यद् ज्ञातव्यं न्यायसिद्धान्तानुसारम् अथवा वैशेषिकसिद्धान्तानुसारं द्रणुकस्य उत्पत्तिर् द्वाभ्यां परमाणुभ्यां भवति त्रेणुकस्य उत्पत्तिर् त्रिभिर्द्रेणुकै भवति अत्र संख्या निश्चिता वर्तते अत्र संख्याया परस्परं परिवर्तनं न भवति इतः परं बहुभिः त्रेणुकैः मिलित्वा एकं नवीनं द्रव्यम् उत्पद्यते तस्य नवीनस्य द्रव्यस्य नाम किमपि दातुं शक्नुमः अस्माभिः अत्र चतुरणुकम् इति नाम दत्तं वर्तते चतुर्भिः त्रश्रेणुभिः एकं चतुरणुकम् किन्तु अत्र यद् ज्ञातव्यम् अत्र चतुर्भिः एव चतुरणुकम् उत्पद्यते इति नास्ति संख्या अधिका एव भवितुं शक्नोति यथा अहम् एकम् उदाहरणं वदामि यदि पटः निर्मेयः तर्हि महान् पटः निर्मेयश्चेत् अधिकानां तन्तूनाम् आवश्यकता भवति लघुपटः निर्मेयश्चेत् न्यूनानां तन्तूनाम् आवश्यकता भवति महान् घटः निर्मेयश्चेत् न्यूनमृत्तिकानाम् आवश्यकता भवति लघुघटः निर्मेयश्चेत् तत्र स्वल्पमृत्तिकानाम् आवश्यकता भवति तत्र नियमः नास्ति एतावत् मृत्तिका अपेक्षिता इति तथा नियमः न भवति तथैव द्रणुकनिर्माणे संख्याया निर्धारणं वर्तते द्वाभ्यां परमाणुभ्याम् एव द्रणुकम् उत्पद्यते त्रिभिर्द्रणुकै एव त्रिश्रेणुः उत्पद्यते तत्र किमर्थम् इत्यादि चर्चा शास्त्रेषु अस्ति किन्तु तदनन्तरं तत्र तथा नियमः नास्ति एवं रूपेण चतुरणुकं पार्थिवं चतुरणुकं पृथिव्याः परमाणुभ्यां पार्थिवं द्रणुकं पार्थिवद्रणुकैः पार्थिवं त्रेणुकं त्रश्रेणुः तथैव चतुरणुकं तथैव पञ्चाणुकं षडणुकं कपालः घटः महती पृथिवी एवं रीत्या महती पृथिवी उत्पन्ना तथैव जलस्य परमाणु द्रणुकं त्रेणुकं चतुरणुकं पञ्चाणुकम् एवं रीत्या महज्जलम् उत्पन्नम् एवमेव रीत्या तेजसः परमाणु द्रणुकं त्रेणुकं चतुर्णुकम् इत्यादि रीत्या महान् तेजः महत् तेजः उत्पन्नः तथैव च वायोः परमाणुः द्रणुकं त्रेणुकं चतुर्णुकम् इत्यादि रीत्या महान् वायुः उत्पद्यते एवं सृष्टे प्रक्रिया सृष्टिनाम पृथिवी जल तेजो वायुनाम उत्पत्ति कथं भवति न्यायशास्त्रानुसारम् एवं व्याख्यानम् अत्र वर्तते एतत् मया अत्र दर्शितम् इदानीम् अहम् अत्र आसम् एवम् इतः वयं तत्र सृष्टिप्रक्रिया कथं भवति इति तत्र अस्माभिः तत्र दृष्टं न्यायदर्शनानुसारम् इदानीं किं ज्ञातम् अस्माभिः पृथिव्याः परमाणुः यः अस्ति अन्तिमः परमाणु नाम यस्य विभागः न भवति यदि यथा घटस्य विभागं कुर्मः परस्परं विभागः घटस्य विभागः मृत्तिका कपालः इत्यादिरीत्या यः सूक्ष्मतरः भागः यस्य विभागः नास्ति अन्तिमः यः अवशिष्यते स एव परमाणु इति उच्यते पृथिव्याः परमाणुः नित्यः वर्तते जलस्यापि परमाणुः नित्यः तेजसः अपि परमाणुः नित्यः वायुः अपि परमाणुः नित्यः तदतिरिक्तम् इदानीं किं जातं द्वाभ्यां परमाणुभ्यां यद् द्रणुकम् उत्पन्नं तद्द्रणुकम् अनित्यं वर्तते यतोहि द्रणुकम् उत्पन्नं यद् उत्पद्यते तद् विनश्यति जातस्य हि ध्रुवमृत्युः अतः द्रणुकम् उत्पन्नम् इति कृत्वा कालान्तरे तस्य अवश्यं विनाशः भविष्यति अतः द्रणुकम् उत्पन्नं यच्च उत्पन्नं तदेव कार्यम् इति उच्यते कार्यं नाम किं यद् उत्पद्यते तत् कार्यं तर्हि द्रणुकम् उत्पन्नम् अतः द्रणुकं कार्यं तर्हि द्रणुकात् आरभ्य महती या पृथिवी यद् ब्रह्माण्डं सर्वं यत्किमपि अस्ति तत्सर्वम् अनित्यं वर्तते अतः अनित्यं कार्यरूपम् इति अस्माभिः प्रतिपादितम् इदानीं द्विविधा तत्र द्विधा विभागः अस्माभिः ज्ञातः इदानीं किं कुर्मः एतेषां पुनः विभागत्रयं चतुर्णां पृथिवी जलतेजवायुनां
एतेषां शरीरम् इन्द्रियं विषयः इति रीत्या न्याय विभागः न्यायशास्त्रे कृतः वर्तते। तर्हि शरीरं पृथिव्याः शरीरं पार्थिवं पार्थिवशरीरं पार्थिव इन्द्रियं पार्थिव विषयः इति प्रथमं। तर्हि पार्थिवं शरीरं किम्? अस्मदीयम्। अस्मदीयं नाम मनुष्याणां शरीरं पशूनां शरीरम्। अस्मिन् पृथिवीलोके यदपि शरीरं दृश्यते, पशूनां वा भवतु, पक्षिणां वा भवतु, मनुष्याणां भवतु, वृक्षाणामपि लतागुल्मादीनामपि यत् शरीरम् अस्ति तत्सर्वं पृथिवीद्वारा निर्मितम् इति कृत्वा तत् पार्थिवं शरीरम्। पार्थिवम् इन्द्रियं किम् अस्ति? अस्माकं घ्राणेन्द्रियं। घ्राणं किं करोति? गन्धस्य ग्रहणं करोति। तर्हि पृथिव्याः गुणः गन्धः। पृथिव्याः गुणस्य गन्धस्य ग्राहकम् इन्द्रियं घ्राणेन्द्रियं, तद् घ्राणेन्द्रियं पार्थिवम् अस्ति, पृथिवीद्वारा निर्मितं वर्तते। इदानीं विषयः, शरीरम् इन्द्रियं च विहाय यत्किमपि अवशिष्यते तत्सर्वं विषयः। तर्हि मृत् पाषाणादि यत्र लिखितं वर्तते, मृत् नाम मृत्तिका, पाषाणः पाषाणादिकं, तर्हि यत्किमपि शरीरं विहाय इन्द्रियं च विहाय यत्किमपि पृथिवी गन्धवती, पृथिवी नाम पृथिव्या लक्षणं वयम् अग्रे करिष्यामः, गन्धवती पृथिवी, यत्र गन्धः भवति सः सा पृथिवी, अतः अस्माकं शरीरम् अपि शरीरे अपि गन्धः अस्ति, अतः अस्माकं शरीरं पार्थिवम् अस्ति। इन्द्रिये अपि गन्धः अस्ति, परन्तु घ्राणेन्द्रिये यः गन्धः वर्तते तस्य गन्धस्य प्रत्यक्षं वयं कर्तुं न शक्नुमः। इदं ज्ञातव्यं सम्यक्तया सर्वैः यत् अस्माकं नासिका दृश्यते, अत्र नासिका, नासिकायाः अन्तः घ्राणं वर्तते, नासिकां वयं द्रष्टुं शक्नुमः, घ्राणेन्द्रियं न दृश्यते। इन्द्रियाणि अतीन्द्रियाणि भवन्ति, इन्द्रियाणि अतीन्द्रियाणि भवन्ति, अर्थात् इन्द्रियाणाम् इन्द्रियद्वारा प्रत्यक्षं कर्तुं वयं न शक्नुमः, अतः घ्राणेन्द्रियं सूक्ष्मम् अस्ति, तद् न दृश्यते। तर्हि शरीरं विहाय इन्द्रियं च विहाय यत्किमपि अवशिष्यते यत्र गन्धः वर्तते तत्सर्वं विषयः। इदानीं द्वितीयमस्ति जलीयं। जलीयं शरीरं किम् अस्ति, कुत्र अस्ति? तर्हि वरुणलोके। अत्र प्रत्यक्षं प्रमाणं नास्ति, अत्र वयम् आगमप्रमाणद्वारा शास्त्रप्रमाणद्वारा एव स्वीकुर्मः, यतोहि यथा अयं पार्थिवलोकः भूलोकः तथैव अन्येपि लोकाः सन्ति इति शास्त्रेषु प्रतिपादितं वर्तते। तर्हि जलस्य स्वामी देवः वरुणदेवः। तर्हि वरुणलोके ये जनाः निवसन्ति तेषां यत् शरीरं भवति तत् जलीयं शरीरं भवति इति प्रतिपादितं वर्तते। अत्र प्रत्यक्षप्रमाणद्वारा वयं तद् साधयितुं न शक्नुमः। द्वितीयमस्ति इन्द्रियं, रसनेन्द्रियं। यथा जिह्वा वर्तते, जिह्वायाः अन्तः एकं यत् इन्द्रियं वर्तते तस्य इन्द्रियस्य नाम अस्ति रसनेन्द्रियं। तद् रसस्य ग्रहणं करोति रसनेन्द्रियं, तद् न दृश्यते। पुनश्च शरीरं विहाय इन्द्रियं च विहाय यत्किमपि जलम् उपलभ्यते नद्यां, समुद्रे, घाटे, तत्सर्वं जलस्य विषयः। तृतीयमस्ति तैजसं। तैजसं शरीरं कुत्र भवति? तर्हि आदित्यलोके। सूर्यलोके ये प्राणिनः निवसन्ति तेषां शरीरं तेजोनिर्मितं भवति, तैजसं भवति, अत एव ते तत्र स्थातुं शक्नुवन्ति। वयं तु तत्र पार्थिवशरीरद्वारा तत्र कोऽपि स्थातुं नैव शक्नोति। आदित्यलोके ये प्राणिनः भवन्ति तेषां शरीरं तैजसं भवति इति पुराणाद्वारा वयं ज्ञातुं शक्नुमः। तैजसम् इन्द्रियं किमस्ति? तर्हि रूपग्राहकं यद् इन्द्रियं, चक्षुरिन्द्रियम्। अत्र कृष्णतारा दृश्यते अस्माकं, तस्य अन्तः चक्षुरिन्द्रियं भवति, चक्षुरिन्द्रियं पश्यति परन्तु चक्षुरिन्द्रियं न दृश्यते, परस्यापि न दृश्यते। वयं चिन्तयामः परस्य चक्षुरिन्द्रियं वयं द्रष्टुं शक्नुमः, अथवा दर्पणे स्वस्यापि चक्षुरिन्द्रियं वयं द्रष्टुं शक्नुमः इति नास्ति। यद् दृश्यते तत् तस्य स्थानं गृहं, तदन्तः चक्षुरिन्द्रियं भवति, तत् सूक्ष्मं भवति, तत् न दृश्यते। इन्द्रियं सर्वथैव अतीन्द्रियं भवति। इदानीमपि शरीरं विहाय इन्द्रियं विहाय यत्किमपि तेजः अस्ति, उष्णस्पर्शवत् अस्ति, उष्णस्पर्शवत् तेजः, अग्नि, बह्नि इत्यादिकं, तत्सर्वं तेजसः विषयः भवति। चतुर्थः अस्ति वायुः। तर्हि वायवीयं शरीरं वायुलोके, वायुलोके ये प्राणिनः भवन्ति तेषां शरीरं वायुनिर्मितं भवति, तत् वयं शास्त्रद्वारा जानीमः। वायवीयम् इन्द्रियं त्वगिन्द्रियम्, अस्माकं यत् शरीरं सर्वं सर्व
सर्व शरीर वर्ती अस्तित्व इंद्रियम सर्व शरीर व्याप्त वर्तते परंतु यद वयम पश्यामः तत्तु चर्म अस्ति चर्म चर्मणि त्वगिंद्रियम अस्ति अस्ति त्वगिंद्रियम वयम न पश्यामः त्वगिंद्रियम किम करोति उष्णं वा शीतं वा स्पर्शस्य उष्ण उष्ण स्पर्शस्य शीत स्पर्शस्य अनुष्ण शीत स्पर्शस्य प्रत्यक्षं कारयति त्वगिंद्रियम तच्च सर्व शरीर वर्ती वर्तते पुनश्च यः वायु अन्यः वायु अत्र प्राणादि अस्ति तथा तर्क संग्रह ग्रंथे लिखितं वर्तते वृक्षादि कंपन हेतु नाम शरीरं विहाय इंद्रियं च विहाय यः कोऽपि वायु लोके वर्तते स वायु वायवीय विषय इति वयं ज्ञातुं शक्नुमः तर्हि पृथ्वी जल तेजो वायुनां सामान्य परिचय कृतः एतेषां द्वैविध्यं भवति नित्यम अनित्यम यत् परमाणु रूपं तत् नित्यं तद् अन्यत् सर्वं अनित्यं तदेव कार्य रूपं उच्यते पुनश्च त्रिविधं भवति शरीर इंद्रिय विषय भेदात् तत्र पार्थिवं शरीरम इंद्रियं विषयः इत्यादि भवद्भिः ज्ञातम् एतस्य पुनः तच्चिन्तनं कृत्वा अभ्यासं भवन्तः कुर्वन्तु अहम् अग्रे गच्छामि अग्रे अस्ति आकाशः काल दिक् एतेषां त्रयाणां सामान्यरूपेण परिचयं ददामि एकम् आकाशः एकः अस्ति आकाशः आकाशं वा इति उभयमपि साधु अस्ति आकाशः एकः अथवा एक आकाशम् एकम् एकमेव वर्तते आकाशम् आकाशं नित्यम् अस्ति नित्यं नाम यस्य कदापि उत्पत्तिर्न जाता यस्य कदापि विनाशोऽपि न भविष्यति यथा परमाणवः नित्याः कदापि तेषाम् उत्पत्तिर्नास्ति कदापि तेषां विनाशः नास्ति आकाशोऽपि नित्यः नाम आकाशस्यापि कदापि विनाशः नास्ति आकाशस्य कदापि उत्पत्तिरपि नास्ति अतः आकाशः नित्यः कालोऽपि नित्यः तथा अस्तु आकाशः नित्यः पुनश्च विभुः विभुः नाम व्यापकं सर्वत्र व्याप्तं वर्तते सर्वत्र यत्र कुत्रापि वयं गच्छामः आकाशः उपलभ्यते अतः आकाशः विभुः अस्ति सर्वव्यापी तथैव कालोऽपि एकः एव अस्ति एकः कालः यद्यपि वयं व्यवहारं कुर्मः क्षणनिमेष एकघण्टा एक क्षणम् इत्यादिरीत्या कालभेदौ वर्तते अद्य श्वः इति परन्तु अयं यः अस्माकं विभागः स विभागः अस्माभिः कल्पितः सूर्यक्रियाधारेण सूर्यस्य या गतिः तां गतिं स्वीकृत्य वयम् एकं दिनम् इति स्वीकुर्मः तत्रैव अर्धभागं कृत्वा रात्रि दिनं तत्रैव चतुर्विंशति होरा इत्यादि अस्माभिः कल्पितः अयं कालः तर्हि यः महान् कालः तस्यैव गर्वे अस्माकं सौकर्याय एवं विभागः अस्माभिः कल्पिताः सन्ति अतः वस्तुतः काले भेदः नास्ति यः भेदः स च औपाधिकः भेदः वास्तविकः भेदः नास्ति अतः कालः एक एव अस्ति पुनश्च कालः नित्यमपि वर्तते कालः अपि एकः नित्यः कालोऽपि विभुः सर्वव्यापी वर्तते यत्र कुत्रापि वयं गच्छामः सर्वत्र कालस्य सत्ता अस्ति तथैव दिक् दिक् अपि एका अस्ति यद्यपि वयं वदामः चत्वारः अथवा केचन वदन्ति दशदिक्षु उपरि अधः चतुर्कोणेषु इति दशदिशः सन्ति इति वदन्ति तथापि प्राची अवाची पूर्वः पश्चिमः इत्यादि यः अस्माकं व्यवहारः अस्ति स च व्यवहारः औपाधिकः यतोहि एकः वस्तु यत्र कुत्रचित् अस्ति एकः वदति अयं मम अपेक्षया पूर्वस्यां दिशि वर्तते पूर्वस्यां दिशि वर्तते अपरः वदति अयं तु मम अपेक्षया पश्चिमायां दिशि वर्तते तर्हि अपेक्षा कृतम् एकोऽपि पदार्थः पूर्वस्यामपि भवितुं शक्नोति स एव पदार्थः अपरस्य कृते पश्चिमायाम् अपरस्य कृते उत्तरस्यां दिशि अपरस्य कृते दक्षिणायां दिशि इति रीत्या तत्र तर्हि प्रश्नः आगच्छति सः पदार्थः कस्यां दिशि अस्ति तर्हि दिशि अस्ति सः यः भेदः अस्माभिः कृतः स तु औपाधिकः भेदः वास्तवभेदः नास्ति यथा स्फटिकं भवति स्फटिकस्य निकटं वयं रक्तपुष्पं स्थापयामश्चेत् तत् स्फटिकं रक्तं दृश्यते तन्नाम तद् रक्तम् इति नास्ति औपाधिकः तत्र रक्तत्वव्यवहारः तत्र पीतपुष्पं निकटे स्थापयामश्चेत् तत् स्फटिकं पीतं दृश्यते तत्र स्फटिकं पीतं नास्ति पीतत्वव्यवहारः अयं व्यवहारः औपाधिकः व्यवहारः इति उच्यते तथैव एकं नित्यं विभु दिक् अपि विभुः वर्तते सर्वव्यापिका वर्तते तर्हि आकाशः कालः दिक् एतेषां त्रयाणाम् एकत्वं वर्तते नित्यत्वं वर्तते विभुत्वं च वर्तते इदानीम् अहम् अग्रे गच्छामि
पृथ्वी जल तेज वायु आकाश काल दिक् आत्मा मन इदानीम् आत्मा आत्मनः द्वैविध्यं न्यायशास्त्रे न्यायदर्शनं वस्तुतः द्वैतदर्शनम् अस्ति यथा अद्वैतवेदान्ते जीवब्रह्मणो अवेदः इति उच्यते परन्तु न्यायदर्शने तथा नास्ति न्यायदर्शने आत्मा आत्मपरमात्मनो भेदः आत्मा नाम जीवात्मा परमात्मा नाम परमात्मा आत्मपरमात्मनो सर्वथा भेदः वर्तते तर्हि आत्मा नाम जीवात्मा जीवात्मसु केचन गुणाः सन्ति तत्र किञ्चित् वैशिष्ट्यं वर्तते परमात्मनि अपि तद्वैशिष्ट्यं वर्तते भेदः क्वचित् क्वचित् अभेदः यथा आत्मा नित्यः अस्ति नाम जीवात्मा अपि नित्यो वर्तते परमात्मा अपि नित्यो वर्तते समानम् आत्मा विभुः अस्ति जीवात्मा अपि विभुः अस्ति परमात्मा अपि विभुः अस्ति सर्वव्यापकः जीवात्मा अपि सर्वव्यापकः परमात्मा अपि सर्वव्यापकः भवति आत्मा सर्वज्ञ अस्ति एतद् अत्र स्लाइड् मध्ये विपरीतं जातं वर्तते भवद्भिः अत्र वस्तुतः एतस्मिन् भागे अत्र परमात्मा एतस्मिन् भागे जीवात्मा इति ज्ञातव्यम् वामतः दक्षिणतः जातः अस्ति एकः अनेकः नित्य ज्ञानवान् आम् इदानीम् अहम् अत्रैव साक्षात् करोमि परमात्मा अत्र अत्र जीवात्मा एवम् इदानीं सम्यक् दृश्यते कबड्डी मध्ये आम् एवं परमात्मा नित्यः जीवात्मा अपि नित्यः परमात्मा विभुः जीवो भी विभुः परमात्मा सर्वज्ञः जीवात्मा अल्पज्ञः एतत् ज्ञातमेव परमात्मा सर्वज्ञः अस्ति जीवात्मा अल्पज्ञः अस्ति परमात्मा एक एव ईश्वरः एक एव अस्ति यद्यपि कल्पभेदेन अवतारभेदेन नामभेदेन तत्र ईश्वरस्य अनेकानि नामानि सन्ति कश्चन वदति शिवः परमात्मा कश्चन वदति विष्णुः परमात्मा कश्चन वदति देवी परमात्मा गणेशो वा परन्तु नाममात्रं तत्र भेदः नाममात्रस्य भेदः परमात्मा एक एव वर्तते जीवस्तु अनेको वर्तते यतो हि मया आरम्भे उक्तम् अत्र इदं द्वैतदर्शनं वर्तते जीवा परमात्मा एक परन्तु जीवात्मा अनेकः नाम प्रतिशरीरं भिन्नः यथा कश्चन एकः चैत्रनामकः जनः अपरं मैत्रः तर्हि मैत्रस्य आत्मा भिन्नः चैत्रस्य आत्मा भिन्नः एवं न चिन्तनीयं परमात्मा एक जीवात्मा एक इति न जीवात्मा अपि जीवात्मसु अपि परस्परं भेदः एवं रीत्या अनेके अनन्ताः जीवात्मानः सन्ति न्यायदृष्ट्या एक एव जीवात्मा एक एव परमात्मा इति नास्ति परमात्मा एक एव अस्ति जीवात्मास्तु जीवात्मा जीवात्मानः अनेके सन्ति प्रतिशरीरं भिन्नः भवति अत्र तु वस्तुतः यदि वयं विचारं कुर्मः आत्मा अत्यन्तं महत्वपूर्णः विषयः बहुविधः अत्र बहु व्याख्यानं कर्तुं शक्यते परन्तु इदानीम् अहं बहु अधिकं न गच्छामि न्यायदृष्ट्या किं स्वीकृतं वर्तते इत्येव अहम् अत्र ज्ञापयामि पुनश्च परमात्मा नित्यज्ञानवान् वर्तते परमात्मनि यद् ज्ञानं तद् न उत्पद्यते तत्तु नित्यज्ञानवान् परमात्मा अस्ति विद्यालयं गत्वा अधीत्य स जानाति इति नास्ति सर्वथैव तस्य ज्ञानं वर्तते स सर्वज्ञोऽपि वर्तते सर्वज्ञ नाम सर्वं जानाति नित्यज्ञानवान् नाम तस्य ज्ञानं न उत्पद्यते तत् स्वाभाविकं वर्तते जीवात्मनि यद् ज्ञानम् अस्ति जीवात्मा तु जन्यज्ञानवान् अर्थात् जीवात्मनि ज्ञानं उत्पद्यते वयं विद्यालयं गत्वा पठामः गुरोः समक्षं गत्वा पठामः जानीमः पुनः विस्मरामः एवम् अस्माकं ज्ञानम् उत्पद्यते विनश्यति च परन्तु यदा ज्ञानं विनश्यति तदा सः संस्कारं जनयति अतः तद्बलेन अस्माकं पश्चात् स्मरणं भवति एतद्विषये वयं पुनः अग्रे चर्चां करिष्यामः एव तर्हि एक अत्र अस्माभिः किं ज्ञातमस्ति समानता कुत्र अस्ति तर्हि नित्यः विभुः इति द्वयोः समानत्वं वर्तते भेदः कुत्र अस्ति परमात्मा सर्वज्ञः जीवात्मा अल्पज्ञः परमात्मा एकः जीवः अनेकः परमात्मा नित्यज्ञानवान् जीवः जन्यज्ञानवान् इति सामान्यरूपेण मया अत्र केचन गुणाः किञ्चित् वैशिष्ट्यं प्रदर्शितम् अन्तिमं यद् अस्माकं द्रव्यं वर्तते तद् द्रव्यमस्ति मनः तर्हि मनः अपि नित्यं वर्तते न्यायदिष्टा न्यायसिद्धान्ते मनः नित्यम् अस्ति सर्वेषु दर्शनेषु एवं स्थितिः नास्ति परन्तु मनः नित्यम् अस्ति किमर्थं यतोहि मनः परमाणुरूपं वर्तते न्यायदर्शने किं भवति
परमाणु रूपम नाम परमाणु अवयवः न भवन्ति अन्तिमः यः अस्माभिः दृष्टः परमाणु नाम अन्तिमः अवयवः तस्य अवयवः नास्ति सः निरवयवः तर्हि यद्द्रव्यं निरवयवं भवति तद् नित्यं भवति इति न्यायसिद्धान्तः वर्तते अतः मनः परमाणुरूपं वर्तते इति कृत्वा परमाणोः कदापि विनाशः न भवति इति मनः अपि नित्यं भवति पुनश्च मनः असङ्ख्यं भवति यतोहि प्रत्येकजीवात्मसु एकं सर्वस्य पार्श्वे एकं मनः वर्तते अतः अनन्ताः जीवात्मानः सन्ति इति कृत्वा सर्वेषां पार्श्वे एकैकं मनः अतिरित्य मनांसि असङ्ख्यानि सन्ति अतः मनः नित्यमस्ति मनः परमाणुरूपमस्ति मनः असङ्ख्यं वर्तते एवं नवद्रव्याणां सामान्यरूपेण मया परिचय उक्तः इदानीं किञ्चित् तत्र द्रव्येषु वैशिष्ट्यं वदामि एतेषु नवद्रव्येषु पृथिवी जलं तेजः वायुः आकाशम् एतानि पञ्चद्रव्याणि भूतपदवाच्यानि भूतद्रव्याणि भूतद्रव्याणि वयं जानीमः पञ्चमहाभूतानि इति एतेषां नामानि पुनश्च मूर्तद्रव्याणि पृथिवी जलं तेजः वायुः मनः एतानि द्रव्याणि मूर्तद्रव्याणि न्यायदृष्ट्या एतेषां नाम भवति मूर्तद्रव्यं पुनश्च विभुद्रव्याणि आकाशः कालः दिक् आत्मा अस्माभिः ज्ञातं खलु एते विभु आकाशः अपि विभुः अस्ति कालोपि विभुः अस्ति दिक् अपि विभुः अस्ति आत्मा अपि विभुः वर्तते सर्वव्यापकं वर्तते एतत् कानिचन भूतद्रव्याणि कानिचन मूर्तद्रव्याणि कानिचन च विभुद्रव्याणि अस्माभिः ज्ञातव्यानि सन्ति इदम् अपरं यत् वाक्यमस्ति एतत् अत्यन्तं महत्त्वपूर्णमस्ति यद्यपि एका एव पङ्क्तिः वर्तते किन्तु तत्र न्यायदर्शने एतस्य अत्यन्तं महत्त्वं भवति द्रव्यं समवायसम्बन्धेन स्वावयवे तिष्ठति अस्य बहुव्याख्यानं न करोमि शनैः शनैः अग्रे आगमिष्यति पुनः एक अत्र बहुविधसम्बन्धानां परिकल्पना न्यायशास्त्रे अस्ति सम्बन्धस्य परिचयः अस्माभिः करणीयः वर्तते किन्तु एकः सम्बन्धः भवति समवायसम्बन्धः तर्हि तस्य व्याख्यानं वयं स्पष्टीकरणं पश्चात् करिष्यामः केचन प्रथमतः एव जानीयुः एव चिन्ता नास्ति ये नावगच्छन्ति तेषां कृते अपि चिन्ता न करणीया अहं वदिष्यामि तर्हि इदानीं पङ्क्तिरूपेण एव शब्दरूपेण एव ज्ञातव्यं द्रव्यं समवायसम्बन्धेन स्वावयवे तिष्ठति तर्हि यथा पटः पटस्य अवयवः तन्तवः तर्हि पटः तन्तुषु तिष्ठति समवायसम्बन्धेन इति एकम् अस्माभिः ज्ञातव्यं वर्तते शब्द इदानीं शब्दशः इदं ज्ञातव्यं पुनश्च अपरमस्ति द्वयोः द्रव्ययोः संयोगसम्बन्धो भवति अत्र सम्बन्धद्वयस्य चर्चा कृता समवायसम्बन्धस्य चर्चा कृता संयोगसम्बन्धस्य चर्चा कृता विशेषतः अहं पुनः अग्रे करिष्यामि एव द्वयोः द्रव्ययोः संयोगसम्बन्धो भवति द्वयोः द्रव्ययोः यदा एकः एकं द्रव्यमस्ति घटः अपरं द्रव्यमस्ति पटः घटपटयोः यः सम्बन्धः सः संयोगसम्बन्धो भवति इदं द्वयं विशेषतः ज्ञातव्यम् अत्र व्याख्यानस्य अपेक्षा इतोपि वर्तते परन्तु अहं तत् पश्चात् करिष्यामि इदं यत् अपरम् अपरा पङ्क्तिः वर्तते पृथिव्यादि चतुष्टयस्य परमाणवः आकाशादि पञ्चकं च नित्यद्रव्याणि इदानीम् अस्माभिः किं ज्ञातं पृथिवी जलं तेजः वायुः एतेषां चतुर्णां परमाणवः नित्यः सन्ति इति ज्ञातमेव पुनश्च आकाशः कालः दिक् आत्मा मनः एतानि पञ्चद्रव्याणि नित्यद्रव्याणि तर्हि कश्चन प्रश्नं कुर्यात् कानि नित्यद्रव्याणि तर्हि एतत् ज्ञातव्यं पृथिव्यादि चतुष्टयस्य परमाणवः आकाशादि पञ्चकं च नित्यद्रव्याणि अहं मन्ये एतावता द्रव्याणां परिचयः अस्माभिः अद्य कृतः एतावत् इदानीं पर्याप्तमस्ति तर्हि यदि प्रश्नः स्युः अथवा किमपि वक्तव्यमस्ति आयोजकस्य चेत् भवन्तः वदन्तु धन्यवादाः समीचीनं महोदय इदानीं ये अस्माकं सर्वेपि अत्र सम्बद्धाः पाठने प्रश्नाः सन्ति चेत् तेषां कृते अवसरः अग्रे एकं प्रश्नं पृच्छामि अहं वाचस्पति वदामि नमो नमः नमो नमः यदि आत्मा विभु अस्ति चेत् सर्वेषाम् आत्मानः परस्परं समाविष्टा भविष्यन्ति सर्वे विभव एतस्य अहम् उत्तरं श्वः दास्यामि यतोहि किञ्चित् अत्र व्याख्यानम् अपेक्षितं भवति एतत् अयं प्रश्नः अत्यन्तं महत्त्वपूर्णः आवश्यकः सम्यक् अस्ति मूर्तद्रव्याणि भेदो कः लौकिकः लौकिके तावत् भूतमूर्तयोः एकरूपता विद्यते तत् कथमिति नैव तत्र मूर्तं नाम अत्र परिभाषा भवति यस्मिन् क्रिया भवति तत् मूर्तं न्यायदर्शनानुसारं यद्यपि मूर्तस्य परिभाषा दर्शनभेदेन परिभाषा विद्यते भिन्नः भवति किन्तु न्यायदर्शनानुसारं यस्मिन् क्रिया भवति तद् द्रव्यं मूर्तद्रव्यं तर्हि
पृथ्वी जलम तेज वायु मन एतेषु पंचसु द्रव्येषु क्रिया भवति, क्रिया मोशन, अतः मूर्त द्रव्याणि अत्र आकाश न आगच्छति, आकाश विभु अत्र आकाशे क्रिया न भवति। द्रव्यस्य स्वरूपं किम्? द्रव्यस्य स्वरूपं यदि लक्षणं वयं वदिष्यामः गुणवत्त्वं, यत्र गुणः भवति क्रिया च भवति तद् द्रव्यम् उच्यते। आकाशे गुणः क्रिया अस्ति, आकाशे अपि गुणः अस्ति, आकाशे शब्दः गुणः अस्ति, संख्या गुणः अस्ति, परिमाणं गुणः अस्ति, वयं चर्चां करिष्यामः श्वः गुणस्य निरूपणे यत् कुत्र कुत्र के गुणाः सन्ति इति। वयं आकाशे क्रिया का अस्ति? आकाशे क्रिया नास्ति, आकाशे क्रिया नास्ति, आकाशे गुणः अस्ति। क्रियाभावे अपि द्रव्यं भवितुम् अर्हति? आम्, गुणः वा क्रिया वा तत्र क्रियाया भवत् क्रिया भवतु एव इति नास्ति, विभू द्रव्येषु क्रिया न भवति। आमाम्, अतः गुणस्य गुणः यदि अस्ति चेत् तद् द्रव्यम् इति वक्तुं शक्नुमः। मम इदानीम् अहं पुनः स्मारयामि, श्वः पञ्चक्षणात् पूर्वं, चतुर्वादनात् पञ्चक्षणात् पूर्वम् अहम् एकं क्विज् तत्र वाट्साप् ग्रूप् मध्ये स्थापयिष्यामि। तर्हि 3:55 तः 4:05 दशक्षणाः तत्र भविष्यन्ति, तन्मध्ये तद् भवद्भिः तत् करणीयम्। इन्द्रियम् अतीन्द्रियम्। आम्, अहं मित्रः वदामि। वदतु मित्र। एकः प्रश्नः आसीत् यत् भवान् उक्तवान् श्वः एकं क्विज रूपेण किमपि भविष्यति, तत्र एवं वक्तव्यम् आसीत् यत् यत् अर्थं भविष्यति तत् साङ्ख्यमतेन अपि दातुं शक्यते, यथा जीवात्मा यत् अस्ति तत्तु एकं नास्ति, अनेकः अस्ति, न्यायेपि अनेकः एव जीवात्मा, तस्य कृते एकम् एका कारिका अपि अस्ति, यथा जनन मरण करणानां प्रतिनियमात् अयुक्पत् प्रवृत्तेषु पुरुष बहुत्वं सिद्धं त्रैगुण्य व्याच्यैव, जीवात्मा अनेकः, पुरुष बहुत्वं न्यायशास्त्रेपि अस्ति, मतभेदः नास्ति तत्र। एतदपि लेखितुं शक्यते? वस्तुतः तत्र किम् अस्ति क्विज् मध्ये तत्र बहु विकल्पीयाः भविष्यन्ति, लेखनीयं नास्ति तत्र। सम्यक्, यतोहि तत्र अधिकः समयः न भविष्यति, सर्वे टङ्कनं कर्तुं न शक्नुयुः, अतः तत्र केवलं क्लिक् करणीयं भविष्यति। सम्यक्, धन्यवादः। मित्र मित्र, भवान् व्यक्तिगतरूपेण प्रश्नं पृच्छतु, काश्यामेव अस्ति, अत्र कक्षायां मास्तु। विश्वनाथ महोदय, श्वः एतत् संयोगतः आरम्भः भविष्यति चेत् वरम्, अहं चिन्तयामि संयोगः एतत्तु मया उक्तं, संयोगसमवाययोः पृथक् व्याख्यानं भविष्यति, एतत् पर्याप्तं नास्ति। अस्तु, अत्र तु केवलम् इदानीं शब्दमात्रेण अवगन्तव्यं, कश्चन यदि तत् इदानीं ज्ञातव्यं द्रव्यं समवायसम्बन्धेन अवयवे तिष्ठति, तस्य तात्पर्यबोधः भवतु न वा इदानीं चिन्ता नास्ति, द्वयोः द्रव्ययोः संयोगसम्बन्धः भवति इति शब्दतः ज्ञातव्यं, तात्पर्यबोधः भवतु न वा। तर्हि अद्यतनकालः समाप्तः। ओङ्कारनारायण महोदयेन एकस्मिन् आत्मनि एकैव मनः, एकस्मिन् आत्मनि एकैव, तर्हि अनेकेषु अनन्तानि, अत एव असङ्ख्यम् इति उक्तं खलु, मनांसि तत्र असङ्ख्यानि मनांसि सन्ति, प्रत्येकस्य आत्मनः एकैकं मनः इति अनेकानि मनांसि, सत्यम्। प्रतिशरीरम् आत्मा भिन्नः, प्रत्यात्मं मनः भिन्नम्, अतः शरीरं भिन्नं, शरीराणि अनेकानि, मनांसि अनेकानि, आत्मानः जीवात्मानः अनेकाः, एवं तेजोपि असङ्ख्यानि, सत्यं तेजः, यतोहि तेजस उत्पत्ति कथं, परमाणु द्रणुकं त्रिणुकम् इति रीत्या पृथिवी उत्पद्यते, जलम् उत्पद्यते, तेजः उत्पद्यते, वायुः उत्पद्यते इति रीत्या तेषां सङ्ख्या अनन्ताः सन्ति। किम् अस्ति सङ्घटने अस्माकं भिन्नमतानि भवितुम् अर्हन्ति, भिन्नं मनः मास्तु इति वदामः, तदर्थं मनसः क्रियमाणः विचारः एकः भवतु इति तत् भवेत् तत्र मतैक्यं भवति, मनः मनसि भेदः भवतु, मतैक्यं भवतु, मतभेदः मास्तु। समानो मन्त्रः समिति समानि अत्र, हरि ओम्, भिन्न भिन्न
मनस्सु भिन्न भिन्न भावः सन्ति यथा सामान्यं तत्र समानता भवेत् इति वेदे उक्तमस्ति यथा भिन्नत्वं तु तत्रापि प्रतिपादितम् आम् आम् एवं सत्यं सत्यं हरि ओम् महोदय परमात्मनः एकत्वात् परमात्मनि निष्ठायां मनसि एकत्वम् आयाति परन्तु परमात्मनि मनः नास्ति चार्वाक दर्शनस्य प्रथमः यः वक्ता बृहस्पति भवता यः उक्तम् आम् चार्वाक दर्शनस्य वक्ता सह कहति देवगुरु बृहस्पति वा तत्र किमस्ति तत्र मतद्वयमस्ति एकः मतमस्ति चार्वाकदर्शनस्य आचार्य चार्वाक नामक एव कश्चन ऋषिः आसीत् इति एकं मतमस्ति तदेव श्रुतमासीत् गुरु आम् अपरम् अस्ति यत् अधिकं यत् ख्यातम् अस्ति तद् देवगुरु बृहस्पति इति उच्यते तत्र किमस्ति यदा देवाः दानवाः च ज्ञानार्थं देवगुरुं प्रति यदा गताः तदा तत्र देव बृहस्पति प्रथमतः किम् उक्तवान् शरीरमेव आत्मा शरीरस्यैव पोषणं करणीयं शरीरस्यैव रक्षा करणीया इति उपदेशं दत्तवान् तदा देवाः अपि प्रतिनिवृत्ताः दैत्यः अपि प्रतिनिवृत्ताः दैत्ये विचारितम् इदानीम् अस्माभिः ज्ञानं प्राप्तं शरीरमेव आत्मा इति ते सन्तुष्टाः जाताः शरीरस्य पोषणार्थमेव ते रतः किन्तु यदा देवाः गताः तैः परस्परं चिन्तनं कृतं तेषां मनसि शङ्का आगता शरीरं तु अनित्यं वर्तते विकारी वर्तते कथं शरीरम् आत्मा भवेत् इति तेषां मनसि प्रश्नः आगतः तर्हि ते पुनः देवगुरुं प्रति गताः ते इदम् अग्रे अग्रे शरीरम् इन्द्रियं मनः इति कृत्वा आत्मज्ञानं देवैः लब्धं परन्तु दानवानां संशयो न जातः तैः विचारः न कृतः इति तेषां तत्रैव अवरुद्धः तर्हि तदेव दर्शनं चार्वाकदर्शनं तद्रीत्या प्रवृत्तम् इति तत् अस्ति अतः एतेन किं भवति ये पाठं श्रुत्वा परस्परं चिन्तनं न कुर्वन्ति तेषाम् एकः गणः अस्ति पुनश्च ये चिन्तनं कुर्वन्ति तेषां भिन्नः गणः एक दैत्यगणः देवगणो इति चारुभाग चारुभक्ति एवं शरीरमेव आत्मा अस्ति तदेव चारुभक्ति तद्विषये वयम् अग्रे प्रमाणविषये यदि अवसरः लभ्यते तद् वक्ष्यामः द्रव्यपदार्थयोः को भेदः इति प्रश्नः महोदय द्रव्यपदार्थयोः श्रुत्वा वयं सर्वे बहु कन्विन्स् अभवन् अभवाम किन्तु अनन्तरं विवेकानन्दस्य विचारं श्रुत्वा वयं सर्वे पुनः तत्र द्वैतं नास्ति इति तथा भवाम नै चिन्ता नास्ति यत् तत्त्वं यत् किमपि भवतु तत्त्वं द्वैतं वा भवतु अद्वैतं वा भवतु अन्तिमं यद् लक्ष्यं परन्तु चिन्तनं मार्गस्तु चिन्तनमार्गेण गन्तव्यं वेदान्तिनः अपि भोजनं कुर्वन्ति अद्वैतसिद्धिं पठन्ति सर्वं व्यावहारिकं कुर्वन्ति परन्तु तेषां मनसि भावः अन्ततो गत्वा अद्वैतम् इति अतः अन्ततः फलं यत्किमपि भवतु तत्त्वं वा द्वैतं वा भवतु अद्वैतं वा भवतु परन्तु पदार्थानां चिन्तनं तु करणीयमेव सम्यक् सम्यक् इदानीं प्रश्नः आसीत् द्रव्यपदार्थयोः को भेदः इति पदार्थाः सप्त तेषु पदार्थेषु एकः पदार्थः द्रव्यं द्रव्यमेव पदार्थः किन्तु द्रव्यातिरिक्तमपि गुणः अपि पदार्थः कर्म यथा भवेत् यथा मनुष्यः इति उक्ते पुरुषोऽपि मनुष्यः स्त्री अपि मनुष्यः परन्तु स्त्रीपुरुषः भेदः अस्ति परन्तु स्त्री अपि मनुष्यः पुरुषोऽपि मनुष्यः तथैव द्रव्यमपि पदार्थः गुणोऽपि पदार्थः कर्म अपि पदार्थः किन्तु द्रव्यभिन्नपदार्थगुणः गुणभिन्नपदार्थः कर्म इति रीत्या पदार्थेषु एतेषां विभागः अवगन्तव्यः अस्तु अहं मन्ये एतावत् अद्य पर्याप्तमस्ति पदार्थस्य अपि किमपि लक्षणम् अस्ति वा आम् पदार्थस्य लक्षणं पदजन्यप्रतीतिविषयत्वं परन्तु इदानीं वयं लक्षणे मध्ये यदि गच्छामः तत्र किञ्चित् काठिन्यं भविष्यति
लक्षणस्य परिचयात् पूर्वं तत्र लक्षणदोषाः वक्तव्याः भविष्यन्ति तदहं पक्षात् वदिष्यामि शनैः शनैः यदि तद् लक्षण लक्षणेषु वयं गमिष्यामः यतो हि पूर्वं प्रथमं किमस्ति सा आपाततः पदार्थानां परिचयः अपेक्षितः तदनन्तरं यदि वयं लक्षणप्रक्रियायां गच्छामः तर्हि लक्षणस्य बोधः सम्यक् कर्तुं शक्यते लक्षणं तु सर्वेषाम् अस्ति पदार्थस्य लक्षणं द्रव्यस्य गुणस्य सर्वेषां लक्षणम् अस्ति एव इदं लक्षणशास्त्रमपि अस्ति न्यायशास्त्रं लक्षणस्य विशदतया अत्र विवेचनं वर्तते किन्तु अत्र इदानीम् अस्मिन् वर्गे प्रायः अहं लक्षणेषु विशेषतः न गच्छामि नमस्ते आम् वदतु वदतु औपाधिकः भेदः अस्ति इति भवान् उक्तवान् तत्र उपाधिर्नाम कः इति कृपया इतोपि विवरितुं शक्यते वा वस्तुतः तत्र किमस्ति उपाधिशब्दस्य प्रयोगः भिन्नभिन्नस्तरेषु अयमेव उपाधिशब्दस्य अर्थः इति इदम् इत्थं तया अत्रापि वक्तुं न शक्यते अत्र अत्यन्तं काठिन्यं वर्तते यथा मया उक्तं जपाकुसुमस्य यदा मया उदाहरणं दत्तं स्फटिकस्य स्थाने तत्र उपाधिः अस्ति तर्हि सः वेदः औपाधिकः वेदः अत्र काले यः वेदः अस्ति औपाधिकः वेदः नाम सूर्यक्रियायां सूर्यक्रियाम् आधारीकृत्य एव काले वेदः भवति अतः अयं वस्तुतः वास्तविकः वेदः नास्ति यत्र वास्तविकः वेदः न भवति अस्माभिः कल्प्यते सः वेदः औपाधिकः वेदः इति उच्यते इदानीं शान्तिमन्त्रं वदामि वयं सर्वे शृणुमः ओम् सर्वे भवन्तु सुखिनः सर्वे सुखिनामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्ति।